श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोः भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। श्रीमते रामानुजाय नमः। श्रीमद्गीताभाष्ये पंचमः अध्यायः तत्र षष्ठः श्लोकः। यान् विशेषः इत्याह सन्न्यासस्तु महाबाहो दुःखमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्म गच्छति। इतः पूर्वं अर्जुनेन पृष्टः सः भगवान् कृष्णः अवदत् तत्र संशयो मास्तु सांख्ययोगौ पृथक् इत्येवं रूपेण ये परं मन्यन्ते यः योगाधिकारी स एव क्रमशः सांख्याधिकारी भूत्वा अनन्तरमेव मोक्षस्य कृते अर्हो भवति इत्येवं रूपेण उच्यमानः यः क्रमः वर्तते सः पंडितानां क्रमः नास्ति, स च क्रमः बालिशानां क्रमः। ते न पंडिताः अपि तु बालाः इति विजानीहि। अतः एकमपि सम्यक् आस्थितः उभयोः फलं विन्दते। एकमपि अनयोर्मध्ये एकम् अवलम्बते चेदपि उभयोः फलं प्राप्नोति। कर्मयोगः मया साधनरूपेण गृहीतः इति कृत्वा त्वया न कदापि शोकः कार्यः, कदापि शोको न कार्यः। अहं ज्ञानाधिकारी नाभवम् इति मा मन्वीथाः। ज्ञानयोगस्य योगेन यत् पदं प्राप्यते तत् पदं कर्मयोगेनापि अवाप्तुं शक्यते। यत् सांख्यैः प्राप्यते योगं तत् प्राप्यते स्थानं तद्योगैरपि गम्यते। कर्मयोगः योऽयम् आश्रमोचितं वर्णोचितं दायित्वोचितं च कर्म अनुतिष्ठति अकर्तृत्वानुसन्धानपूर्वकं फलापेक्षां विना भगवदाराधनरूपं कर्म यः करोति सः तादृश ज्ञानपरिपाकेन कृतेन कर्मणा ज्ञानयोगिना यत् स्थानं प्राप्तं मोक्षरूपं स्थानं तत् गम्यते प्राप्यते अनेनापि। तत्र संशयो मास्तु। एकं सांख्यं च योगं च यः पश्यति स पश्यति। यः तस्य साधनत्वं सम्यग् रूपेण अवगत्य अनुतिष्ठति सः तं परमपुरुषं पश्यति, साक्षात्करोति। वैकल्पिकं सांख्यं योगं च यः पश्यति इत्येवं रूपेण विकल्परूपेणैव इदम् उभयं समेत्यैव इति न। आचार्याः रामानुजार्याः स्पष्टरूपेण भाष्ये कर्मयोगस्य साक्षात् मोक्षसाधनत्वं वर्तते। अतः हे अर्जुन त्वदीयं कर्म कुरु। किं कर्म? युद्धं कर्म, पलायनं मास्तु। त्वदीयं किं कर्म? अध्ययनं कर्म। त्वदीयं कर्म किम्? अध्यापनं कर्म। तत्कर्म कुरुष्व। तेनैव ज्ञानयोगिना प्राप्यमाणमपि फलम् अवाप्तुं शक्यते। तत्र संशयो नास्ति। तत्र कश्चन विशेषः वर्तते, तद्भक्ति इयांस्तु विशेषः। हे महाबाहो, अयोगतः सन्यासस्तु आप्तुं दुःखम्।
कर्मयोगः नास्ति चेत् कर्मसन्न्यासः नाम ज्ञानयोगः आप्तुं दुःखं भवति। यः कर्मयोगी स एव ज्ञानयोगस्य कृते अधिकारी भवितुमर्हति। कर्मयोगः नास्ति, केवलं ज्ञानयोगः आश्रितः, तेन ज्ञानयोगेन साधनानुष्ठानं कर्तुं न शक्यते। किमर्थमिति चेत् अन्तः विद्यमानं निखिलं पापादिकं नष्टमेव न, संस्कारः एव नास्ति। शरीरस्य कृतेन संस्कारः, परिवारस्य कृतेन संस्कारः, शारीरं संस्कृतमेव न भवति चेत् तेन क्रियमाणं ज्ञानरूपम् उपासनं कार्याय न कल्पते, साधनाय न भवति, फलाय न भवति। अतः स्पष्टयति, पश्यतु, इदमुपदेशादिकम् अर्जुनं निमित्तं कृत्वा भगवान् श्रीकृष्णः अस्मत्कृते एव करोति। हे महाबाहो, दष्टाः पुष्टाः बलिष्ठाः ब्रह्मचारिणः महाबाहवः किमपि कर्तुं साधयितुं शक्ताः, तथापि न करोति चेत्, अतः हे महाबाहो, हे अर्जुन, त्वं तु सर्वथा शक्तः, तथापि कर्मयोगं न करोति चेत् त्वदीयं दायित्वोचितं वर्णोचितं आगतं कर्म, प्रजारक्षणरूपं कर्म, सत्प्रजारक्षणरूपं कर्म तन्न करोति चेत् सांख्येन नाम ज्ञानयोगेन स्थानं प्राप्तुं शक्यं न भवति। तदत्यन्तं दुःखम्। कर्मयोगद्वारा अवाप्तं पक्वं ज्ञानं वर्तते खलु। कीदृशं कर्म पक्वं ज्ञानं? कर्मणि अपि भगवद् आराधनरूपेण क्रियमाणं तत् अनुसन्धानं, तेन सुखं तत्। अतः वदति, हे महाबाहो, अयोगतः सन्न्यासस्तु आप्तुं दुःखं। योगयुक्तो मुनिः अचिरेण ब्रह्म, अत्यन्तं वेगेन, चिरेण न चिरेण अधिगच्छति। न चिरेण नाम अचिरेण, शीघ्रं। कः? योगयुक्तः। योगः नाम कर्मयोगः। कर्मयोगेण युक्तः एव मुनिः, मननशीलः। कर्म यद्वर्तते तत्कृते वर्णोचितम् आश्रमोचितं दायित्वोचितं तत् करोति। कुर्वन् सर्वत्रापि मननं करोति। किं मननं करोति? इदं कर्म मत्कृते वर्णोचितं दायित्वोचितं आश्रमोचितम् आगतं कर्म, तत्कर्म मदीयम् आराधनरूपं कर्म, भगवद् आराधनरूपं कर्म। इदं कर्म अहं करोमि इति मत्कृते कर्तृत्वभावना तत्र न भवेत्, फलाभिकाङ्क्षापि न भवेत्। इत्येवं रूपेण अनुसन्धानपूर्वकं यदि करोति तत्कर्म तत्कृते मोक्षाय भवति, अचिरेणैव भवति। तदपि केवलं सांख्ययोगः इति चेत्, सांख्यमिति चेत्, ज्ञानयोगः इति चेत् वेगेन न भवति, तत्र महान् कालव्ययः। यतोहि पापं नष्टं वा न वा इति न जानाति खलु। मृत्युतरणं नास्ति चेत् अमृतत्वाय न कल्पते। अमृतत्वस्य कृते अधिकारी स एव भवति यः मृत्युना पापेन स्वीयेन पूर्णरूपेण शुद्धः। अशुद्धः न भवितुमर्हति। तच्छुद्धिः केन कथं भवति? कर्मणा एव भवति। केन कर्मणा भवति? त्वत्कृते यत् दायित्वोचितं वर्णोचितम् आश्रमोचितं कर्म वर्तते तेनैव भवति। अत एव त्वदीय प्रारब्धकर्मानुगुणमेव त्वत्कृते तस्मिन् कुले जन्म, तस्मिन् वर्णे जन्म, तस्मिन् दायित्वे नियुक्तिः, तस्मिन् काले नियुक्तिः, तत्तद्देशे प्रवेशः सर्वं भवति। अन्यथा यत्र कुत्रापि जातस्य अन्यत्र कुत्रापि ग्रहणं स्थितिः इति कथं भवेत्? सर्वमपि तत्सर्वम् अनुसृत्यैव भवति। अतः अस्मत्कृते यत् कर्म आगतं तत् कर्म अस्माभिः कर्तव्यमेव। कदापि कर्मचोरैः न भाव्यम्। साधुः चेत् साधुकर्म अनुष्ठेयमेव तेन। यद्वर्तते दायित्वोचितं वर्णोचितं
पूर्वजैः सर्वैः अपि आचार्यैः गुरुभिः अनुगृहीतं सर्वं तेन अनुष्ठेयमेव कर्तव्यमेव। पश्यतु तदेव भाष्ये स्पष्टयति संन्यासः ज्ञानयोगः तु अयोगतः कर्मयोगाद् हृते योगस्य योगेन विना इत्यर्थः। योगः नास्ति चेत् नाम कर्मयोगः नास्ति चेत् कर्मयोगाद् हृते प्राप्तुम् अशक्यः। कः अशक्यः? संन्यासः अशक्यः। कः संन्यासः? कर्मसंन्यासः। कर्मसंन्यासः नाम कः? ज्ञानयोगः। ज्ञानयोगः कर्मयोगेन विना प्राप्तुं शक्यः नास्ति। कर्मयोगो नास्ति चेत् ज्ञानयोगः न भवति इत्यर्थः। कर्मयोगेन विना प्राप्तः ज्ञानयोगः फलाय न भवति। मैं केवल उपासना करूंगा ऐसा करके वहां पहुंच जाते हैं तो उपासना नहीं होगी, क्योंकि कर्म से उनका पाप नष्ट ही नहीं हुआ है। कौन सा कर्म से? मेरे लिए जो कर्म है उस कर्म से, वो तो करना ही पड़ेगा। अतः स्पष्टयति योगयुक्तः कर्मयोगयुक्तः स्वयमेव मुनिः। स्वयमेव योगयुक्तः इति चेत् स्वयमेव मुनिः। मुनिः नाम मननशीलः। किं मननं करोति? आत्ममननशीलः। आत्मानुसन्धानं कर्मणि अपि करोति। परमात्मानुसन्धानं करोति। परमात्मा आराधनरूपं करोति। कर्तृत्वत्यागपूर्वकं करोति। फलापेक्षां विना करोति। मदीयं दायित्वम् इदं कर्म भगवद् आराधनरूपम् इति विचिन्त्य करोति। अतः मननशीलः सुखेन कर्मयोगं साधयित्वा, सुखेन अनायासेन, वहाँ तकलीफ भी नहीं है, अनायासेन साधयित्वा न चिरेण न शीघ्रम् इति। चिरं नाम बहुकालं, न चिरं नाम अल्पकालेनैव इत्यर्थः। अल्पेनैव कालेन अल्पेनैव प्रयत्नेन अनायासेनैव यत् अल्पकालेन एव ब्रह्म अधिगच्छति। ब्रह्म परमपुरुषं परमात्मानं मोक्षम् अवाप्तव्यं फलम् अधिगच्छति, आत्मानं प्राप्नोति। ज्ञानयोगयुक्तस्तु महता दुःखेन ज्ञानयोगं साधयति। केवलं ज्ञानयोगे विद्यमानः महता दुःखेनैव ज्ञानयोगं मोक्षं साधयति। तत्र तु महान् क्लेशः, यतोहि पापविपाकः एव नाभूत् खलु। यद् अनुभोक्तव्यं प्रारब्धकर्मादिकं तन्न भुक्तं। किमर्थं न भुक्तं? कर्तव्यं कर्म न कृतं। ब्राह्मणरूपेण जनिं प्राप्तवान्, ब्राह्मण्यं कर्म यद्वर्तते सन्ध्योपासनादिकम् अग्निहोत्रादिकं नित्यनैमित्तिकादिकर्मादिकं न कृतं, तर्हि कर्मचोरः अभवत्, पापविमोकः एव नाभूत्। केवलं ध्यानं करोमि इति एकत्र गुहायाम् अवतिष्ठते चेत् तेन न हि मोक्षः शक्यः, ब्रह्मप्राप्तिः शक्या। अतः वदति दुःखसाध्यत्वात् दुःखप्राप्यत्वात् आत्मानं चिरेण प्राप्नोति। तदानीं तत्कृते भवति न भवति इति न, तत्तु महान् कालः अपेक्षितः, कदाचित् जन्मान्तरमपि अपेक्षितं स्यात्। उपभुज्यमानं पूर्णमेव न भुज्यते, उपभोक्तव्यं भवति। अस्मिन् जन्मनि कर्मचोरः भवति चेत् आगामि जन्म तेन निरीक्षणीयमेव। यदि कृतं न कर्तव्यं न कृतं, यन्न कर्तव्यं तत्कृतं, तर्हि इतोपि उत्तमं जन्म अपि न प्राप्नोति, अधोधो जन्म प्राप्नोति। अतः चिरम् इति चेत् बहुकालं तेन निरीक्षणीयमापतति। अतः कर्मयोगेनैव ज्ञानयोगः अपि सुकरो भूत्वा परमपुरुषप्राप्तौ सुलभः मार्गः भवति, स तु दुःखदः मार्गः एव। अतः इयांस्तु विशेषः इत्येवं रूपेण भगवत्पादः रामानुजाचार्यः तत् श्लोकमुद्धृत्य तत्कृते भाष्यम् उपपाद्य अस्मत्कृते कर्मयोगस्य माहात्म्यम् उपपादयन् अनुग्रहमकरोत्। संन्यासस्तु महाबाहो दुःखमाप्तुमयोगतः, योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति। श्रीमते रामानुजाय नमः।